महत्तारं शक्तेः पौत्रमकल्मषं पराशरात्मजं वन्दे शुकतातं तपोनिधिं व्यासाय विष्णुरूपाय व्यासरूपाय विष्णवे नमो वै ब्रह्मनिधये वासिष्ठाय नमो नमः अविकाराय शुद्धाय नित्याय परमात्मने सदैकरूपरूपाय विष्णवे सर्वजिष्णवे यस्य स्मरणमात्रेण जन्मसंसारबन्धनात् विमुच्यते नमस्तस्मै विष्णवे प्रभविष्णवे नमः समस्तभूतानामादिभूताय भूभृते अनेकरूपरूपाय विष्णवे प्रभविष्णवे ॐ नमो विष्णवे प्रभविष्णवे वैशम्पायन उवाच श्रुत्वा धर्मानशेषेण पावनानि च सर्वशः युधिष्ठिरः शान्तनवं पुनरेवाभ्यभाषत युधिष्ठिर उवाच दैवतं लोके किंवाप्येकं परायणं स्वन्ताकं कमर्चन्तः आत्मयुर्मानवा शुभं को धर्मः सर्वधर्माणां भवतः परमो मतः किं जपन्मुच्यते जन्तुर्जन्म संसारबन्धनात् भीष्म उवाच जगत्प्रभुं देवदेवम् अनन्तं पुरुषोत्तमं स्तुवन्नाम सहस्रेण पुरुषः सततोत्थितः तमेव चार्चयन् नित्यं भक्त्या पुरुषमव्ययं ध्यायन् स्तुवन्नमस्यं च यजमानस्तमेव च अनादिनिधनं विष्णुं सर्वलोकमहेश्वरं लोकाध्यक्षं स्तुवन् नित्यं सर्वदुःखादिगोपवे ब्रह्मण्यं सर्वधर्मज्ञं लोकानां कीर्तिवर्धनं लोकनाथं महद्भूतं सर्वभूतभवोद्भवम् एष मे सर्वधर्माणां धर्मोऽधिकतमो मतः यद्भक्त्या पुण्डरीकाक्षं स्तवैरर्चेत नः सदा परमं यो महत्तेजः परमं यो महत्तपः परमं यो महद्ब्रह्म परमं यः परायणं पवित्राणां पवित्रं यो मङ्गलानां च मङ्गलं दैवतं देवतानां च भूतानां यो व्ययः यतः सर्वाणि भूतानि भवन्त्यादियुगागमे यस्मिंश्च प्रलयं यान्ति पुनरेव युगक्षये तस्य लोकप्रधानस्य जगन्नाथस्य भूपते विष्णोर्नाम सहस्रं मे शृणु पापभयापहम् यानि नामानि गौणानि विख्यातानि महात्मनः ऋषिभिः परिगीतानि तानि वक्ष्यामि भूतये ऋषिर्नाम्नां सहस्रस्य वेदव्यासो महामुनिः छन्दोनुष्टुप्तथा देवो भगवान् देवकीसुतः अमृतांशोद्भवो बीजं शक्तिर्देवकीनन्दनः त्रिसामाहृदयं तस्य शान्त्यर्थे विनियुज्यते विष्णुं जिष्णुं महाविष्णुं प्रभविष्णुं महेश्वरम् अनेकरूपदैत्यान्तं नमामि पुरुषोत्तमम् अस्य श्रीविष्णुर्दिव्यसहस्रनामस्तोत्रमहामन्त्रस्य श्रीवेदव्यासभगवान् ऋषिः अनुष्टुप् छन्दः श्रीमहाविष्णु परमात्मा श्रीमन्नारायणो देवता अमृताशुद्भवो भानुरिति बीजं देवकीनन्दनः षष्ठेति शक्तिः उद्भवक्षोभनो देव इति परमो मन्त्रः शङ्खभृन्नन्दकी चक्रीति कीलकं शार्गधन्वगदाधर इत्यस्त्रं रथाङ्गपाणिरक्षोभ्य इति नेत्रं त्रिसामासामगस्सामेति कवचम् आनन्दं परब्रह्मेति योनिः ऋतुः सुदर्शनकाल इति दिग्बन्धः श्रीविश्वरूप इति ध्यानं श्रीमहाविष्णुप्रीत्यर्थे सहस्रनाम जपे विनियोगः ध्यानं क्षीरोदन्वत्प्रदेशे शुचिमणिविलसत्सैकते मौक्तिकानां मालाक्लुप्तासनस्तस्फटिकमणिनिभैर्मौक्तिकैर्मण्डिताङ्गः शुभ्रैरभ्रैरदभ्रैरुपरि विरचितैर्मुक्तपीयूषवर्षैः आनन्दीना पुनीयात् हरिणशङ्खपाणिर्मुकुन्दः भूपादो यस्य नाभिर्विहरसुरनिलक्ष्य
सूर्यो च नेत्रे कर्णावाशा शिरोधोर्मुखमपि गहनो यस्य वास्तेयमब्धिः अन्तस्तं यस्य विश्वं सुरनरकल्पो भोगि गन्धर्वदैत्यैः चित्रं रं यतेतं त्रिभुवनवपुषं विष्णुमीशं नमामि। ॐ नमो भगवते वासुदेवाय। शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वहारं गगनसदृशं मेघवर्णं शुभाङ्गं लक्ष्मीकान्तं कमलनयनं योगिवृद्ध्यानगम्यं वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथं। श्यामं पीतकौशेयवासं श्रीवत्साङ्गं कौस्तुभोद्भासिताङ्गं पुण्योपेतं पुण्डरीकाक्षं विष्णुं वन्दे सर्वलोकैकनाथं। नमः समस्तभूतानामादिभूताय भूकृते अनेकरूपरूपाय विष्णवे प्रभविष्णवे। सशङ्खचक्रं सकिरीटकुण्डलं सपीतवस्त्रं सरसीरुहेक्षणं सहारवक्ष्यस्थलशोभिकौस्तुभं नमामि विष्णुं शिरसा चतुर्भुजम्। छायायां पारिजातस्य हेमसिंहासनोपरि आसीनमम्बुदश्यामम् आयताक्षमलङ्कृतं चन्द्राननं चतुर्बाहुं श्रीवत्साङ्गितवक्षसं रुक्मिणी सत्यभामाभ्यां सहितं कृष्णमाश्रये। हरिः ॐ। विश्वं विष्णुर्वषट्कारो भूतभव्यभवत्प्रभुः भूतकृद्भूतभूद्भावो भूतात्मा भूतभावनः भूतात्मा परमात्मा च मुक्तानां परमागतिः अव्ययः पुरुषः साक्षी क्षेत्रज्ञोऽक्षर एव च योगो योगविदां नेता प्रधानपुरुषेश्वरः नारसिंहवपुः श्रीमान् केशवः पुरुषोत्तमः सर्वशिवस्थाणुः भूतादिर्निधिरव्ययः सम्भवो भावनो भर्ता प्रभवः प्रभुरीश्वरः स्वयंभूः शम्भुरादित्यः पुष्कराक्षो महास्वनः अनादिनिधनो धाता विधाता धातुरुत्तमः अप्रमेयो ऋषिकेशः पद्मनाभो मरप्रभुः विश्वकर्मा मनुस्त्वष्टा स्तविष्टस्तविरो ध्रुवः अग्राह्य शाश्वत कृष्णो लोहिताक्ष प्रदर्दनः प्रभुतत्रिककुधाम पवित्रं मङ्गलं परम् ईशानः प्राणद प्राणो ज्येष्ठ श्रेष्ठ प्रजापतिः हिरण्यगर्भो भूगर्भो माधवो मधुसूदनः ईश्वरो विक्रमे धन्वी मेधावी विक्रमक्रमः अनुत्तमो दुरादर्शः कृतज्ञकृतिरात्मवान् सुरेश शरणं शर्मा विश्वरेताः प्रजाभवः अह संवत्सरो व्यालः प्रत्यय सर्वदर्शनः अज सर्वेश्वर सिद्धः सिद्धि सर्वाधिरच्युतः वृषा कपिरमे आत्मा सर्वयोगविनिस्मृतः वसुर्वसुमना सत्यः समात्मा संवितः समः अमोघ पुण्डरीकाक्षो वृषकर्मा वृषाकृतिः रुद्रो बहुशिरा बभ्रुर्विश्वयोनिषु शीर्षवाः अमृत शाश्वत स्थाणुः वरारोहो महातपः सर्वगः सर्वविद्वानुः विश्वक्सेनो जनार्दनः वेदो वेदविदव्यङ्गो वेदाङ्गो वेदवित्कविः लोकाध्यक्ष सुराध्यक्षो धर्माध्यक्ष कृताकृतः चतुरात्मा चतुर्व्यूहः चतुर्द्रष्ट चतुर्भुजः राजिष्णुर्भोजनं भोक्ता सहिष्णुर्जगदादिजः अनघो विजयो जेता विश्वयोनि पुनर्वसुः उपेन्द्रो वामनः प्रांशुः अमोघः शुचिरूर्जितः अतीन्द्रः संगः सर्गो धृतात्मा नियमो यमः वेद्यो वैद्यः सदा योगी वीरः माधवो मधुः अतीन्द्रियो महामायो महोत्साहो महाबलः महाबुद्धिर्महावीर्यो महाशक्तिर्महाद्युतिः अनित्येशवपो श्रीमान् अमेयात्मा महात्रिदृक् महेश्वासो मणिभर्ता श्रीनिवास सताङ्गतिः
अनिरुद्धसुरानन्दो गोविन्दो गोविदाम्पतिः मरीचिर्दमनो हंसः सुपर्णो भुजगोत्तमः हिरण्यनाभसुतपाः पद्मनाभः प्रजापतिः अमृत्यो सर्वदृक्सिंहः सन्धाता सन्धिमान् स्थिरः अतो दुर्दर्शन शास्ता विश्रुतात्मा सुरारिः गुरुर्गुरुतमो धाम सत्य सत्यपराक्रमः निमिषो निमिषास्रग्वी वाचस्पतिरुदारधीः अग्रणीर्ग्रामणी श्रीमान् न्यायो नेता समीरणः सहस्रमूर्धा विश्वात्मा सहस्राक्ष सहस्रपात् आवर्तनो निवृत्तात्मा संवृता संप्रमर्दनः संवर्तको वह्निर्नरिणो धरणीधरः सुप्रसाद प्रसन्नात्मा विश्वभुग्विभुः सत्कर्ता सत्कृता साधुर्जग्नुर्नारायणो नरः असंख्येयो प्रमेयात्मा विशिष्ट शिष्टकृच्छुचिः सिद्धार्थ सिद्धसङ्कल्पः सिद्धिः सिद्धिसाधनः वृषाही वृषभो विष्णुः वृषपर्वा वृषोदरः वर्धनो वर्धमानश्च विविक्तश्रुतिसागरः सुभुजो दुर्धरो वाग्मी महेन्द्रो वसुदो वसुः नैकरूपो बृहद्रूपः शिविविष्टप्रकाशनः ओजस्तेजोदितिधरः प्रकाशात्मा प्रतापनः रुद्धः स्पष्टाक्षरो मन्त्रश्चन्द्राशुल्भास्करद्युतिः अमृताशोद्भवो भानुः शशबिन्दु सुरेश्वरः औषधं जगतः सेतुः सत्यधर्मपराक्रमः भूतभव्यभवन्नाथः पवनापावनो नलः कामः कामकृत्कान्तः कामप्रदः प्रभुः युगादिकृत्युगवत्तो नैकमायो महाशनः अदृश्यो व्यक्तरूपश्च सहस्रजिदनन्तजित् इष्टो विशिष्टशिष्टेष्टा शिखण्डी नवशो वृषः क्रोधः क्रोधकृत्कर्ता विश्वबाहुर्महीधरः अच्युता प्रतिदा प्राणः प्राणदो वासवानुजः अपामिधिरधिष्ठानमप्रमत्ता प्रतिष्ठितः स्कन्दधरो दुर्योधनो वायुवाहनः वासुदेवो बृहद्भानुः वादिदेवः पुरन्दरः अशोकस्तारणशूरः शूरशौरिजनेश्वरः अनुकूलशतावर्तः पद्मी पद्मनिवेक्षणः पद्मनाभोरविन्दाक्षः पद्मगर्भशरीरभृत् महर्षिरुद्धो वृद्धात्मा महाक्षो गरुडध्वजः अतुलशरभो भीमः समयज्जो हविर्हरिः सर्वलक्षणलक्षण्यो लक्ष्मीवासमतिञ्जयः वीक्षरो रोहितो मार्गो हेतुर्धामोदरः सः महीधरो महाभागो वेगवानमिताशनः उद्भवक्षोभनो देवः श्रीगर्भ परमेश्वरः करणं कारणं कर्ता विकर्ता गहनो गुहः व्यवसायो व्यवस्थानः संस्थानस्थानदो ध्रुवः परर्धि परमस्पष्टः तुष्टः पुष्टः शुभेक्षणः रामो विरामो विरजो मार्गो नेयो नयोनयः वीरः शक्तिमतां श्रेष्ठो धर्मो धर्मविदुत्तमः वैकुण्ठः पुरुषः प्राणः प्राणदा प्रणवः पृथुः हिरण्यगर्भशत्रुघ्नो व्याप्तो वायुरधोक्षजः ऋतुः सुदर्शनकालः परमेष्टि परिग्रहः उग्रः संवत्सरो दक्षो विश्रामो विश्वदक्षिणः विस्तारस्थावरस्थाणुः प्रमाणं बीजमव्ययम् अर्थो महाकोशो महाभोगो महाधनः अनिर्विण्णः सविष्टो भूधर्मयूपो महामघः नक्षत्रनेमिर्नक्षत्री क्षमा क्षामा समीहनः यज्जयिजो महेजश्च क्रतुः सत्रं शताङ्गतिः सर्वदर्शी विमुक्तात्मा सर्वज्ञो ज्ञानमुत्तमम् सुव्रता सुमुखः सूक्ष्मः सुघोषः सुखदः सुहृत् मनोहरोजितक्रोधो वीरबाहुर्विधारणः स्वापनः स्वपनो व्यापी नैकात्मा नैककर्मकृत् वत्सलो वत्सी रत्नगर्भो धनेश्वरः धर्मकृत्
वह्नि सदसक्षरमक्षरम् अविज्ञाता सहस्रांशुर्विधाता कृतलक्षणः गभस्तिनेमि सत्त्वस्थः सिंहो भूतमहेश्वरः आदिदेवो महादेवो देवेशो देवभृद्गुरुः उत्तरो गोपतिर्गोप्ता ज्ञानगम्या पुरातनः शरीरभूतभृद्भोक्ता कवीन्द्रो भूरिदक्षिणः सोमपामृतपः सोमः पुरुचित्पुरुषोत्तमः विनयोजय सत्यसन्धो दाशार्हः सात्वतां पतिः जीवो विनयिता साक्षी मुकुन्दो मितविक्रमः अम्बो निधिरनन्तात्मा महोदतिशयोत्तकः अजो महर्षः स्वाभाव्यो जितामित्र प्रमोदनः आनन्दो नन्दनो नन्दः सत्यधर्मा त्रिविक्रमः महर्षि कपिलाचार्यः कृतज्ञो मेदिनीपतिः त्रिपदस्त्रितदाशक्षो महाशृङ्गः कृतान्तकृत् महावराहो गोविन्दः सुषेण गणकाङ्गदी गुह्यो गभीरो गहनो गुप्तश्चक्रगदाधरः वेदाः स्वाङ्गोजितः कृष्णो दृढः सङ्कर्षणोच्युतः वरुणो वारणो वृक्षः पुष्कराक्षो महामनाः भगवान् भगवानन्दी वनमाली हलायुधः आदित्यो ज्योतिरादित्यः सहिष्णुर्गतिसत्तमः सुरन्वा कण्डपर्षरुतारुणो द्रविणप्रदः दिवस्पृक् सर्वदृग्भ्यासो वाचस्पतिरयो निजः त्रिसामा सामगः सामा निर्वाणं भेषजं भिषक् संन्यासकृच्छमा शान्तो निष्ठा शान्तिपरायणं सुशाङ्गा शान्तिदः स्रष्टा कुमुदः कुवलेशयः गोहितो गोपतिर्गोप्ता वृषभाक्षो वृषप्रियः अनिवर्ती निवृत्तात्मा संक्षेपाक्षेमवृक्षिचव श्रीवत्सवक्षाः श्रीवासः श्रीपति श्रीमताम्बरः श्रीधः श्रीशः श्रीनिवासः श्रीनिधिः श्रीविभावनः श्रीधरः श्रीकरः श्रेयः श्रीमान् लोकत्रयाश्रयः स्वक्षः स्वङ्गः शतानन्दो नन्दिर्ज्योतिर्गणेश्वरः विजितात्मा विधेयात्मा सत्कीर्तिश्चिन्न संशयः उर्मीर्न सर्वतश्चक्षुः अनीश शाश्वतस्थिरः भूषयो भूषणो भूतिर्विशोकशोकनाशनः अर्चिष्मानर्चितः कुम्भो विशुद्धात्मा विशोधनः अनिरुद्धो प्रतिरतः प्रद्युम्नो मितविक्रमः कालनेमिनिहावीरः शौरी शूरजनेश्वरः त्रिलोकात्मा त्रिलोकेशः केशव केशिहा हरिः कामदेव कामपालः कामी कान्तः कृतागमः अनिर्देशवपुर्विष्णुः वीरो नन्दो धनञ्जयः ब्रह्मण्यो ब्रह्मकृत् ब्रह्म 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 विवर्धनः ब्रह्मविद्ब्राह्मणो ब्रह्मी ब्रह्मज्ञो ब्राह्मणप्रियः महाक्रमो महाकर्मा महातेजा महोरगः महाक्रतुर्महायज्वा महायज्ञो महाहविः स्तव्यः स्तवप्रियः स्तोत्रं स्तुतिस्तोतारणप्रियः पूर्णः पूरयिता पुण्यः पुण्यकीर्तिरनामयः मनोजवस्तीर्थकरो वसुरेता वसुप्रदः वसुप्रदो वासुदेवो वसुर्वसुमनाभिः सद्गति सत्कृति सत्ता सद्भूति सत्परायणः शूरसेनो यजुश्रेष्ठः सन्निवासः सुयामुनः भूतवासो वासुदेवः सर्वसुनिलयो नरः दर्पः दर्पदो दृप्तो दुन्दरोधापराजितः विश्वमूर्तिर्महामूर्ति नित्यमूर्तिरमूर्तिमान् अनेकमूर्तिरव्यक्तः शतमूर्ति शताननः एकोनैकः सवगाकिं यत्तत्परमनुत्तमं लोकबन्धुर्लोकनाथो माधवो भक्तवत्सलः सुवर्णवर्णो हेमाङ्गो वराङ्गश्चन्दनाङ्गदी वीरः विषमा शून्यो धृताशीलश्चलश्चलः अमानीमानदो मान्यो लोकस्वामी त्रिलोककृत् सुमेधा मेधयो धन्यः सत्यमेधाधराधरः तेजो वृषो द्युतिधरः सर्वशस्त्रभृताम्बरः प्रग्रहो निग्रहो व्यग्रो नैकशृङ्गो गदाग्रजः चतुर्मूर्ति चतुर्बाहो चतुर्व्यूह चतुर्गतिः चतुरात्मा चतुर्
निवृत्तात्मा दुर्दयो दुरतिक्रमः दुर्लभो दुर्गमो दुर्गो दुरावासो दुरारिः शुभांगो लोकसारंगः सुतन्तुस्तन्तुवर्धनः इंद्रकर्मा महाकर्मा कृतकर्मा कृतागमः उद्भवः सुन्दरः सुन्दो रत्ननाभः सुलोचनः अर्को वाजसनः शृंगी जयन्तः सर्वविजयी सुवर्णबिन्दुरक्षोभ्यः सर्वभागीश्वरेश्वरः महाभ्रदो महागर्तो महाभूतो महानिधिः कुमुदा कुन्दर कुन्दः पर्जन्य पावनो निलः अमृताशो मृतवपुः सर्वज्ञ सर्वतोमुखः सुलभः सुहृदः सिद्धः शत्रुजिच्चत्रुतापनः न्यग्रोधौदुम्बरोऽश्वत्थः शानोरान्द्रनिषूदनः सहस्राशी सप्तजिह्वः सप्तैधार सप्तवाहनः आमूर्तिरणगोचिन्त्यो भयकृद्भयनाशनः अनुग्रहकृशः स्थूलो गुणभृन्निर्गुणो महान् आद्रुता स्वद्रुता स्वास्यः प्राग्वंशो वंशवर्धनः भारभृत्कथितो योगी योगीश सर्वकामदः आश्रमाश्रमणः क्षामः सुवर्णो वायुवाहनः धनुर्धरो धनुर्वेदो दण्डो दमयति दमः अपराजितः सर्वसहो नियन्ता नियमो यमः सत्त्ववान् सात्विकः सत्यः सत्यधर्मपरायणः अभिप्राय प्रियार्होरः प्रियकृत्प्रीतिवर्धनः विहाय सगतिज्योतिः सुरुचिर्हुतभुग्विभुः रविर्विरोचनः सूर्यः सवितारविलोचनः अनन्तो हुतभुर्भोक्ता सुखदो नैकजोग्रजः अनिर्विघ्नः सदामर्षि लोकाधिष्ठानमद्भुतः सनातनमः कपिलः कपिलव्ययः स्वस्तिदा स्वस्तिकृत् स्वस्ति स्वस्तिभुः स्वस्ति दक्षिणः आरोग्रा कुण्डली चक्री विक्रम्योर्जितशासनः शब्दादिः शब्दसः शशिरः शर्वरीकरः अक्रूरापेशलो दक्षो दक्षिणाक्षमिनाम्बरः विद्वत्तमो वीतभयः पुण्यश्रवणकीर्तनः उत्तारणो दुष्कृतिः पुण्यो दुःस्वप्ननाशनः विरहारक्षणः सन्तो जीवना पर्यवस्थितः अनन्तरूपोऽनन्तश्रीः चिदमन्युर्भयापहः चतुरस्रो गभीरात्मा विदिशो व्यादिशो दिशः अनादिर्भूर्भुवो लक्ष्मीः सुवीरो रुचिराङ्गदः जननो जनजन्मादिर्भीमो भीमपराक्रमः आधारनिलयो धाता पुष्पहास प्रजागरः ऊर्ध्वः सत्पथाचारः प्राणः प्रणवापनः प्रमाणं प्राणनिलयः प्राणभृत्प्राणजीवनः तत्त्वं तत्त्वविदेतात्मा जन्ममृत्युजरादिगः भूर्भुवस्वस्तरुस्तारः सविता प्रपितामहः यज्जो यज्जपतिर्यज्वा यज्जाङ्गो यज्जवाहनः यज्जभृद्यज्जकृद्यज्जी यज्जभुग्यज्जसाधनः यज्जान्तकृद्यज्जगुह्यमन्नमन्नादयेव च आत्मयोनि स्वयं जातो वैखानः सामगायनः देवकीनन्दनः स्रष्टा क्षितीश पापनाशनः शङ्खभृन्नन्दकी चक्री शार्गधन्वगदाधरः रथाङ्गपाणिरक्षोभ्यः सर्वप्रहरणायुधः सर्वप्रहरणायुध ॐ नमः इति वनमाली गदी शाकी शङ्की चक्री चनन्दकी श्रीमन्नारायणो विष्णुः वासुदेवो विरक्षतु उत्तरपीठिका इतीदं कीर्तनीयस्य केशवस्य महात्मनः नाम्ना सहस्रं दिव्यानामशेषेण प्रकीर्तितं य इदं शृणुयात् नित्यं यश्चापि परिकीर्तयेत् नाशुभं प्राप्नुयात् किञ्चित् सोमुद्रेय च मानवः वेदान्तगो ब्राह्मणस्य क्षत्रियो विजयी भवेत् वैश्योधनसमृद्धः स्यात् शूद्रः सुखमवाप्नुयात् धर्मार्थी प्राप्नुयात् धर्मम् अर्थार्थी चार्थमाप्नुयात् कामान् अवाप्नुयात् कामी प्रजार्थी प्राप्नुयात् प्रजाम् भक्तिमान्य सदोत्थाय शुचिस्तद्गतमानसः सहस्रं वासुदेवस्य नाम्नामेतत् प्रकीर्तयेत् यशः प्राप्नोति विपुलं ज्ञातिप्राधान्यमेव च अचलां श्रियमाप्नोति श्रेयः प्राप्नोत्यनुत्तमम्
न भयं क्वचिदाप्नोति वीर्यं तेजश्च विन्दति भवत्यरोगो द्युतिमान् पररूपगुणान्वितः रोगार्तो मुच्यते रोगात् बद्धो मुच्येत बन्धनात् भयान्मुच्येत भीतस्तु मुच्येतापन्नापदः दुर्गाण्यतितरत्याशु पुरुषोत्तमं ध्रुवन्नाम सहस्रेण नित्यं भक्तिसमन्वितः वासुदेवाश्रयो मर्त्यो वासुदेवपरायणः सर्वपापविशुद्धात्मा याति ब्रह्म सनातनं न वासुदेवभक्तानाम् अशुभं विद्यते क्वचित् जन्म मृत्युजरा व्याधिभयं नैवोपजायते एवं स्तवमधीयानः श्रद्धा भक्तिसमन्वितः युज्येतात्मसुखशान्ति श्रीदुर्स्मृतिकीर्तिभिः न क्रोधो न च मात्सर्यं न लोभो नाशुभामतिः भवन्ति कृतपुण्यानां भक्तानां पुरुषोत्तमे द्यौः सचन्द्रार्कनक्षत्राखं दिशो भूर्मभोदति वासुदेवस्य वीर्येण विद्रुतानि महात्मनः ससुरासुरगन्धर्वं सयक्षोरगराक्षसं जगद्वशे वर्ततेदं कृष्णस्य सचराचरम् इन्द्रियाणि मनोबुद्धिः सत्त्वं तेजो बलं धृतिः वासुदेवात्मकान्याहुः क्षेत्रं क्षेत्रज्ञ एव च सर्वागमानामाचारः प्रथमं परिकल्पते आचारप्रभवो धर्मो धर्मस्य प्रभुरच्युतः ऋषयः पितरो देवा महाभूतानि धातवः जङ्गमं छेदं जगन्नारायणोद्भवं योगो ज्ञानं तथा साङ्ख्यं विद्याः शिल्पादिकर्म च वेदाः शास्त्राणि विज्ञानमेतत् सर्वं जनार्दनात् एको विष्णुर्महद्भूतं पृथग्भूतान्यकेशः त्रीलोकान् व्याप्य भूतात्मा भुङ्क्ते विश्वभुगव्ययः इमं स्तवं भगवतो विष्णो व्यासेन कीर्तितं पठेद्य इच्छेत् पुरुषः श्रेयः प्राप्तुं सुखानि च विश्वेश्वरमजं देवं जगतः प्रभवाव्ययं भजन्ति ये पुष्कराक्षं न ते यान्ति पराभवं न ते यान्ति पराभवं ॐ नम इति अर्जुन उवाच विशालाक्ष पद्मनाभसुरोत्तम भक्तानामनुरक्तानां त्राता भव जनार्दन श्रीभगवानुवाच यो मां नाम सहस्रेण स्तोतुमिच्छति पाण्डव सोऽहमेकेन श्लोकेन स्तुत एव न संशय ॐ नम इति व्यास उवाच वासनात् वासुदेवस्य वासितं भुवनत्रयं सर्वभूतनिवासोऽसि वासुदेव नमोऽस्तुते श्रीवासुदेव नमोऽस्तु ॐ नम इति पार्वत्युवाच येनोपायेन लघुना विष्णोर्नाम सहस्रकं पठ्यते पण्डितैर्नित्यं श्रोतुमिच्छाम्यहं प्रभो ईश्वर उवाच श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं रामनाम वरानन ॐ नम इति ब्रह्मोवाच नमोऽस्मनन्ताय सहस्रमूर्तये सहस्रपादाक्षिशिरोरुबाहवे सहस्रनाम्ने पुरुषाय शाश्वते सहस्रकोटियुगधारिणे नमः सहस्रकोटियुगधारिणे नमः ॐ नम इति संजय उवाच यत्र योगेश्वर कृष्णो यत्र पार्थो धनुर्धरः तत्र श्रीर्विजयो भूते ध्रुवानीतिर्मतिर्मम श्रीभगवानुवाच अनन्याश्चिन्तयन्तो मां ये जनाः पर्युपासते तेषां नित्याभियुक्तानां योगक्षेमं भवाम्यहं परित्राणाय साधूनां विनाशाय च दुष्कृतां धर्मसंस्थापनार्थाय सम्भवामि युगे युगे आर्ता शिथिलाश्च भीताः घोरेषु च व्याधिषु वर्तमानाः संकीर्त्य नारायण शब्दमात्रं विमुक्तदुःखाः सुखिनो भवन्ति कायेन वाचा मनसैर्यैवा बुद्ध्यात्मना वा प्रकृते स्वभावात् करोमि यद्यत् सकलं परस्मै नारायणायेति समर्पयामि। इति श्रीमहाभारते शतसहस्रिकायां संहितायां वैयासिक्याम् आनुशासनिकपर्वणि